संस्कृतभाषायाः अध्ययनं कर्तव्यम्। अस्याः एका शैली वर्तते। अनया शैल्या संस्कृतभाषाव्यवहारः कर्तव्यः। तत्र बहवः किं कुर्वन्ति, भाषान्तरसंस्कारबलेन भाषान्तरे तत्तद्वाक्यानि यथा प्रयुज्यन्ते तथा प्रयुञ्जते बहवः शब्दाः, बहून् शब्दान् तथा प्रयुञ्जते। संस्कृतभाषाम् अधीत्यापि संस्कृतभाषाशब्दानेव प्रयुञ्जते बहवः, परन्तु प्रयोगशैलिस्तु भाषान्तरे दृष्टा या शैली सा भवति। तथा बहुत्र व्यवहारः, बहुषु जनेषु एतादृशः व्यवहारः अस्माभिः दृष्टः। परन्तु भाषापि शिक्षयितव्या, तत्र भाषाशब्दाः अपि अध्येतव्याः। एवं भाषायाः काचित् शैली वर्तते, तया शैल्या संस्कृतभाषाव्यवहारः कर्तव्यः। तत्र भाषान्तरेषु इत्युक्ते तत्र अर्थस्तु तत्र प्रत्यायनीयः अर्थः एक एव भवति, प्रतिपादनीयः अर्थः एक एव भवति, परन्तु प्रतिपादनार्थं या शैली तत्तद्भाषासु भवति ताम् अनुसृत्य वाक्यप्रयोगः अस्माभिः कर्तव्यः भवति। तत्र संस्कृतभाषायाः काचित् शैली वर्तते, प्रयोगे कश्चन प्रकारः अस्ति, सः प्रकारः अवश्यं ज्ञातव्यः। तत्र केचन एवं कुर्वन्ति, तत्र कांश्चन शब्दान् जानन्ति, अनन्तरम् इत्युक्ते भाषान्तरशैल्या संस्कृतभाषाशब्दानां प्रयोगः कदाचित् अध्ययनकाले शोभेत, अध्ययन अनन्तरं तु एतादृशरीत्या प्रयोगः नैव शोभते। संस्कृतभाषायाः या शैली वर्तते इत्युक्ते, यदि भाषान्तरशैल्या संस्कृतभाषाप्रयोगः क्रियते तर्हि संस्कृतज्ञानां तच्छ्रवणे किञ्चित् अस्वारस्यं भवति मनसि। तत्र कथमेवम् अनेन उच्यते, एवम् उच्यते खलु अनेन इति तत्र मनसि अस्वारस्यं भवति। अतः अस्याः भाषायाः या शैली वर्तते सा अपि अस्माभिः शिक्षयितव्या। तत्र एकम् उदाहरणं वक्तुमिच्छामि। तत्र केनचित् इदम् एकं वाक्यमेव, तत्र किमुक्तमस्ति, मम संस्कृतभाषा नागच्छति इति केनचित् प्रयोगः कृतः। इत्युक्ते अहं संस्कृतं न जानामि इति वक्तव्यं। नागच्छति इति अयमर्थः, यद्यपि आगच्छति नागच्छति इत्ययं संस्कृतशब्दः एव, मम संस्कृतभाषा नागच्छति इति संस्कृतवाक्यमेव तत्, परन्तु अत्र प्रयोगप्रकारस्तु भाषान्तरीयः अस्ति। भाषान्तरे एतदर्थकः धातुः प्रयुज्यते, आगमनार्थकः धातुः भाषान्तरे प्रयुज्यते। संस्कृतभाषायां तु अस्याः